सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय
सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ
गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय
सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः
सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय
सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः
सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणी सूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय
सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा। ॐ गृणीसूर्याः आदित्याः ॐ ह्रीं ह्रीं सूर्याय सहस्रकिरणराय मनोवाञ्छितफलं देहि देहि स्वाहा।